अथ पर्जन्यशान्तिः. ॐ श्रीगुरुभ्यो नमः. हरिः ॐ श्रीगणेशाय नमः. ॐ यत्क्रीडथमरुतरुष्टिवन्त आप इव सद्धियञ्चोधवध्वे अभिक्रन्दस्तनयगर्भमाधा उदन्वता परिदीयारथेन धृतिं सुकर्षविषितन्यञ्च समाभवन्तो त्वतानि पादाः त्वन्त्याचिदच्युताग्ने पशुर्नयवसे धामाः यत्ते अजरवना वृश्चन्ति शिक्वसः अग्ने भूरिणि तव जातवेदो देवस्वधावो मृतस्य धामा याश्च माया मायिनां विश्वमिन्वत्वे पूर्वे सन्दधुः पृष्टबन्धो दिवो नो वृष्टिं मरुतोररीध्वं प्रपिन्वत वृष्ट नो अश्वस्य धाराः अर्वाङ्गेतेन स्तनयित्नुनेह्यपो निषिञ्चन्नसुरः पितानः पिन्वन्त्यपो मरुतः सुदानवः पयो घृतवद्विदथेष्वा भुवः अत्यन्नमिहे विनयन्ति वाजिनमुत्सं दुहन्ति स्तनयन्तमक्षितम् उदप्लुतो मरुतस्तागुंयत्तवृष्टिं ये विश्वे मरुतो जुनन्ति क्रोशातिगर्दा कन्येव तुन्नापेरुन्तुञ्जानापत्येव जाया धृते नद्या वा पृथिवीमधुना समुक्षतपयस्वतीः कृणुताप ओषधीः ऊर्जं च तत्र सुमतिं च पिन्वथ यत्रा नरो मरुतस्सिञ्चथा मधु उदुत्यञ्चित्रम् ओर्वभृगुवच्छुचिमप्नवानवदाहुवे अग्निगुंसमुद्रवाससम् आसवगुंसवितुर्यथा भगस्येव भुजिगुंहुवे अग्निगुंसमुद्रवाससम् हुवे वातस्वनं कविं पर्जन्यक्रन्द्यगुं सहः अग्निगुंसमुद्रवाससम् एतद्वा अपान्नामधेयम् एतद्वा अपान्नामधेयं गुह्यं यदा धावामान्दासु ते शुक्रशुक्रमाधुनोमीत्याहापामेव नामधेयेन गुह्येन दिवो वृष्टिमवरुन्धे शुक्रं ते शुक्रेण गृह्णामीत्याहैतद्वा अह्नोरूपं यद्रात्रिः सूर्यस्य रश्मयो वृष्ट्या ईशते स्म एव रूपेण सूर्यस्य रश्मिभिर्दिवो वृष्टिञ्चावयत् त्यावयत्यास्मिन्नुग्रा अचुच्य उरित्याह यथा यजुरे वै तत्ककुहगुं ककुहगुं रूपं वृषभस्य रोचते बृहदित्याहैतद्वा अस्य ककुहगुं रूपं यद्वृष्टिरूपेणैव वृष्टिमवरुन्धे वृष्टिमवरुन्धे यत्ते सोमादाभ्यं नामजाहृवेत्याहैष हवै हविषा हविर्यजति योदाभ्यं
गृहीत्वा सोमायजुहोति परा वा एतस्यायुः प्राण एति योः योगुंसुं गृह्णात्यानः प्राण एतु परावत इत्याहाजुरेव प्राणमात्मन् धत्ते मृतमसि प्राणायत्वेति हिरण्यमभिव्यनित्यमृतं वै हिरण्यमायुः प्राणो मृते नैवायुरात्मन् धत्ते शतमानं भवति शतायुः पुरुषशतेन्द्रिय आयुष्येवेन्द्रिये प्रतितिष्ठत्यप उपस्पृशति भेषजं वा आपो भेषजमेव कुरुते ॐ शान्तिश्शान्तिश्शान्तिः हरिः ॐ काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी भूमोऽयं क्षोभरहितः सज्जनाः सन्तु निर्भयाः ॐ तत्सत् कृष्णार्पणमस्तु।